श्रीगणेशाय नमः। अथ श्री शनैश्चरस्तवराजः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमाम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखे कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठेन्नित्यं शौरिर्नाम बलैर्युतां सुखे पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखे कण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तो शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशिः कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रे सुग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतविरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना
सौरेच्च छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजान् पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरो तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समे पुष्पाक्षताम्बरे विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणाञ्च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनिश्चरः दत्त्वा राज्ञै वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनिश्चरस्येमं चकारस्तवमुत्तमां शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखे कण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठेन्नित्यं शौरेर्नाम बलैर्युतां सुखे पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखे कण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तो शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशिः कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो
धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रे सुग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतविरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेच्च छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजान् पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरो तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरे विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणाञ्च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनिश्चरः दत्त्वा राज्ञै वरः कामं शनिश्चान्तर्दधे तदा